four verses are all some things that usually after any kind of undertaking, it be ritual, it be anything, it's all about putting out our intention that may the society be on the righteous path, may the rulers that we have, may they take the righteous path so that everybody's welfare is taken care. Let all of us treat the animals that around us, pets around us, anything like let they be taken care. So everything you are putting out that intentionality there. So when you are seeking something good, that means you're also more motivated to follow that path. So it's every time we are telling ourselves, I want good, I be good, I will do good, kind of a thing. So swasti prajabhyah, swasti, स्वस्ति स्वस्ति prajabhyah, प्रजाभ्यः प्रजाभ्यः bhyah, भ्यः bhyah, भ्यः bha. भ भ्यः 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 Yes. भ्यः Paripalayantam, परिपालयन्तां परिपालयन्तां न्यायेन मार्गेण न्यायेन मार्गेण या न्यायेन मार्गेण महीं महिषाः महीं महिषाः महीं महिषाः गोब्राह्मणेभ्य गोब्राह्मणेभ्य गोब्राह्मणेभ्यः शुभमस्तु नित्यम्। शुभमस्तु नित्यं लो शोभन्यस्तु नित्यं लोका समस्ता लोका समस्ता लोका समस्ता सुखिनो भवन्तु। सुखिनो भवन्तु। सुखिनो भवन्तु। काले वर्षतु। काले वर्षतु। काले वर्षतु। पर्जन्यः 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 पृथिवी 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 सस्यशालिनी। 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 देशोऽयं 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 क्षोभ शोभ क्षोभ क्षोभ शोभ क्ष क्ष क्षोभ क्षोभ रहितः प क्षोभरहितः। Go ahead. क्षोभरहितः शोभरहितः। ब्राह्मणा ब्राह्मण सन् ब्राह्मणा सन्तु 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 निर्भयाः निर्भयाः। निर्भयाः। स्वस्ति प्रजाभ्यः परिपालयन्ताम् स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः न्यायेन न्यायेन मार्गेण मार्गेण महीं महीं महिषा महिषा गोब्राह्मणेभ्यः शुभमस्तु नित्यम्। गोब्राह्मणेभ्यः शुभमस्तु नित्यम्। लोका समस्ताः सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। काले वर्षतु पर्जन्यः। काले वर्षतु पर्जन्यः। पृथिवी सस्यशालिनी। पृथ्वी सस्यशालिनी। देशोऽयं क्षोभरहितः। देशोऽयं क्षोभरहितः। ब्राह्मणाः सन्तु निर्भयाः। ब्राह्मणाः सन्तु निर्भयाः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ता सुखिनो भवन्तु। काले वर्षतु पर्जन्यः। पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितः। ब्राह्मणाः सन्तु निर्भयाः। Continuation of the same idea. This is also wishing the well-being of everything that is around us.